हरि ओम। देहि सौभाग्यमारोग्यम देहि मे परमं सुखम रूपम देहि जयम देहि यशो देहि दुसोजहि। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। उपस्थिताः समेऽपि श्रोतारः ये अस्मिन् गणे आत्मानं नियोजितवन्तः अथ च इदं अमुम गणं ये प्रचालयन्ति तेषां समेषाम् अहं हृदयेन कार्तज्ञं बिभर्मि। अस्मिन् गणे च ये चकासति श्रोतुं तेषामपि जनानां तेषामपि समेषाम् अहं हृदयेन कार्तज्ञं बिभर्मि। अनन्तरं स्वकीयं विषयम् उपस्थापयामि। यथा भवन्तः जानन्ति यद् गतदिवसे राधीक्षयोर्यस्य विप्रसनः इति अनुशासनं यावत् पाठः संजातः आसीत्। अद्य हि प्रत्याङ्गभ्यां श्रुवः पूर्वस्य कर्ता इत्यनुशासनादारभ्य पाठः प्रचलिष्यति। अतः अहं भूमिकां विनैव साक्षात् स्वकीयं विषयम् उपस्थापयामि। प्रत्याङ्गभ्यां श्रुवः पूर्वस्य कर्ता इति चतुष्पदात्मकमिदं सूत्रं। प्रत्याङ्गभ्याम् इत्येकं पदं, श्रुवः इति द्वितीयं पदं, पूर्वस्य इति षष्ठ्यन्तं तृतीयं पदं, अथ च कर्ता इति प्रथमान्तं चतुर्थं पदं। प्रत्याङ्गभ्याम् इत्यत्र हि प्रतिश्च आङ् च ताभ्याम् इति प्रत्याङ्गभ्याम् इति, अर्थात् प्रतिपूर्वक यः श्रुधातुः आङ्गपूर्वकश्च यः श्रुधातुः तस्य श्रुधातोः पूर्वस्य यः कर्ता तस्मिन् कर्तरि या तस्य कर्तुः संप्रदान संज्ञा भवति इति सूत्रस्य सामान्यः अर्थः इति अनुशासनस्य सामान्यं तात्पर्यं। किन्तु न ज्ञायते यत् पूर्वस्य कर्ता कः भवति, पूर्वकर्तृत्वेन कस्य ग्रहणं, पूर्वकर्तृत्वेन कस्य बोधः इति सूत्रस्य स्पष्टव्याख्यानाय सूत्रस्य तात्पर्यं प्रतिपादयितुम् अवश्यमेव किञ्चित् व्याख्यानम् अपेक्षते। तत्र भवद्भिः पूर्वं श्रुतमेव यद् अभिनिविशश्च इत्यत्र यथा अभिनि इत्यनयोः उपसर्गयोः द्वन्द्वसमासः कृतः वर्तते, यतः यत्र इतरेतरयोगद्वन्द्वः भवति तत्र उभयपदार्थस्य प्राधान्यात् प्रत्येकस्मिन्नपि पदार्थे अन्वयः भवत्येव। अत्रापि प्रत्याङ्गभ्याम् इत्यत्र हि प्रत्युपसर्गस्य आङ् इत्युपसर्गस्य च इतरेतरयोगद्वन्द्वसमासः कृतः विद्यते। अतः प्रतिपूर्वक श्रुधातुः स्यात् अथ च आङ्गपूर्वक वा श्रुधातुः स्यात् अथवा प्रत्याङ्गपूर्वकः श्रुधातुः स्यात्। कुत्रापि कर्तुः संप्रदान संज्ञा भवति पूर्वस्य कर्तुः। प्रतिपूर्वक श्रुधातोः यतो हि यद्यपि श्रुधातुः श्रवणार्थके विद्यते किन्तु उपसर्गो हि धात्वर्थ बलादन्यत्र नीयते। प्रहाराहार संहार विहार परिहारवती इति सिद्धान्तरीत्या यद्यपि अस्ति श्रुधातुः श्रवणार्थके तथापि प्रतिपूर्वक आङ्गपूर्वक शृणोति ही प्रतिज्ञाने वर्तते, अभ्युपगमे वर्तते।
प्रतिपूर्वक श्रु धातुः आंगपूर्वकश्च श्रु धातुः अभ्युपगमे वर्तते प्रतिज्ञाने वर्तते। सूत्रे पूर्वस्य यत् पदं विद्यते तस्य पूर्वस्य अर्थः अस्ति व्यापारः। स च व्यापारः प्रतिज्ञानपूर्वकः, स च व्यापारः अभ्युपगमरूपः। एवं अभ्युपगमरूपः यः व्यापारः तस्य व्यापारस्य आश्रयः यः कर्ता तस्य कर्तुरेव संप्रदान संज्ञा भवति। पुनः कथयामि, पूर्वस्य इति यत् पदं विद्यते तत् पूर्वपदस्य व्यापारः। अत्र व्यापारः अर्थः पूर्वशब्दः दिशावाचकः अथवा कालवाचकः नास्ति। पूर्वशब्दः अत्र व्यापारवाचकः। स च व्यापारः प्रतिज्ञानरूपः, स च व्यापारः अभ्युपगमरूपः प्रेरणारूपः। स च व्यापारः प्रेरणात्मकः व्यापारः। प्रेरणात्मकः यः व्यापारः तस्य व्यापारस्य आश्रयः यः कर्ता तस्य कर्तुरेव संप्रदान संज्ञा भवति। यतोहि स्वीकृतिः अभ्युपगमः परेण प्रयुक्तस्य सतः भवति। अभ्युपगमः परेण प्रयुक्तस्य सतः भवति। कश्चन जनः कामपि वार्तां कश्चन जनः किमपि स्वीकरोति चेत् तदा तत्र परेण प्रयुक्तस्य अन्यः जनः तं प्रेरितवान् यद् भवन्तः इदं कार्यं कुर्वन्तु, भवन्तः इदम् आचरणम् आचरन्तु, अतः भवन्तः इदं कार्यं कुर्वन्तु, भवन्तः इदम् आचरणं स्वीकुर्वन्तु आचरन्तु इति वाक्यं श्रुत्वा, इति वाक्यमेव प्रेरणात्मकः। प्रेरणात्मकं वाक्यं श्रुत्वा अन्यः जनः यः शृणोति तं वाक्यं तद्वाक्यं यः शृणोति सः तथा विधम् आचरणं करोति। अतः पूर्वशब्दः व्यापारवाचकः, व्यापारश्च प्रेरणारूपः। अतः प्रेरणारूपस्य व्यापारस्य यः आश्रयः कर्ता तस्य कर्तुरेव संप्रदान संज्ञा भवति। यथा तदेव उक्तम् आभ्यां परस्य शृणोतेः। आभ्याम अर्थात प्रतिपूर्वक अथवा आंगपूर्वक परस्य शृणोतेः अर्थात यह शृणु धातुः तस्मिन् योगे संबंधे अर्थात प्रतिपूर्वकः यह श्रु धातुः तद्धातु निष्पन्नं यत् क्रियावाचकं पदं तत्पद घटितं यद वाक्यं तस्मिन् वाक्ये प्रेरणारूपस्य व्यापारस्य आश्रयः यः कर्ता तस्य कर्तुः संप्रदान संज्ञा भवति। तदेव उक्तं योगे पूर्वस्य प्रवर्तनारूपस्य वृत्तौ अस्य सूत्रस्य वृत्तौ अस्य सूत्रस्य विवरणे स्वयमेव ग्रंथकारः लिखति यद् पूर्वस्य प्रवर्तनारूपस्य एतेन किम् आयाति यद् सूत्रे अस्मिन् यद् पूर्वपदं निहितं विद्यते, यद् सूत्रे अस्मिन् पूर्वपदं पठितं विद्यते, पठितम् अस्ति तद् पूर्वपदस्य न दिशावाचकः पूर्वपदं न वा कालवाचकं पूर्वपदं किन्तु प्रवर्तनारूप क्रियायाः वाचकं क्रियावाचकत्वेन पठितं पूर्वपदम् अस्मिन् सूत्रे। सा च क्रिया सा च व्यापारः प्रवर्तनारूपः प्रेरणारूपः। अतः प्रेरणारूपस्य व्यापारस्य आश्रयः यः कर्ता भवति तस्य कर्तुरेव अनेन सूत्रेण संप्रदान संज्ञा। तदेव लिखितं यद् प्रवर्तनारूपस्य व्यापारस्य कर्ता संप्रदान संज्ञं स्यात्। इदमपि ज्ञातव्यं यतः अनेन सूत्रेण
कर्तुरेव संप्रदान संज्ञा क्रियते। अतः सामान्यतः कर्तरि प्रथमा विभक्ति भवति, यतोहि यह व्यापाराश्रयः भवति। सः एव कर्ता, यह धात्वर्थ व्यापाराश्रयः सः एव तत्प्रातिपदिकमेव कर्तृत्वेन प्रसिद्धम्। अतः अत्र प्रथमा विभक्तेः सामान्यतया प्रथमोपस्थितत्वात् प्रथमा विभक्तेः प्राप्तिरस्ति। तां प्रबाध्य, तां प्रथमा विभक्तिं प्रबाध्य अनेन अनुशासनेन अनेन सूत्रेण च संप्रदान संज्ञा क्रियते। यथा उदाहरणमस्ति विप्राय गां प्रतिशृणोति अथवा विप्राय गां आशृणोति। विप्राय गां प्रतिशृणोति इत्यस्य अस्मिन् वाक्ये यद् विप्रपदं विद्यते तद् विप्रपदस्य संप्रदान संज्ञा, किन्तु सूत्रार्थस्य समन्वयः कथम् इति मुख्यः विषयः। तो सूत्रम ही किं करोति, यद् पूर्वस्य तो प्रवर्तनारूपस्य व्यापारस्य आश्रयः वर्तते विप्रः कथम् इति इत्येव प्रतिपादनीयम्। प्रवर्तनारूपस्य व्यापारस्य आश्रयः विप्रः कथं विद्यते। तत्र विप्रेण श्रुतं यद् धर्मबुद्ध्या कश्चन राजा कश्चन धनिकः गोहदानं करोति, तद् श्रुत्वा सः विप्रः तस्य राज्ञः पार्श्वे तस्य धनिकस्य पार्श्वे गत्वा उक्तवान् यद् इदम् अमुम गां मह्यं देहि। तो अमुम गां मह्यं देहि इति श्रुत्वा सः धनिकः इदं निश्चिनोति, इदं निश्चयं करोति यद् त्वत्कृते इमाम् अमुम गां अहं दास्यामि। एवं सति तो विप्रेण यद् उक्तं यद् इमाम गां अथवा अमुम गां मह्यं देहि इति वचनं प्रोक्तं विप्रेण, तो विप्रेण प्रोक्तं यद्वचनं तद्वचनं श्रुत्वैव धनिकः अथवा तद्वचनं श्रुत्वैव सः राजा तस्य विप्रस्य कृते गोः दानं करोति। अतः यतः सः राजा अथवा सः धनिकः विप्रेण प्रयुक्तं यद्वाक्यं मह्यं गां देहि इति वाक्यं श्रुत्वा प्रेरितः जातः यद् अस्य गोः दानम् अस्य विप्रस्य कृते कर्तव्यमस्ति। अतः प्रेरणारूपः यः व्यापारः जातः विप्रप्रोक्तं वचनं श्रुत्वा यः विप्रेण प्रोक्तं यद्वचनं तद्वचनं श्रुत्वा राज्ञः मनसि या भावना जाता या प्रेरणा जाता यद् अस्य गोः दानम् एतस्य विप्रस्य कृते कर्तव्यमस्ति इति तो प्रेरणाया जाता तस्य प्रेरणारूपस्य व्यापारस्य आश्रयः कर्ता कः, तो तस्य प्रेरणारूपस्य व्यापारस्य आश्रयः कर्ता राजा एव विप्रः एव। अतः विप्रपदात् प्रथमा विभक्तिः प्राप्ता भवति, यतोहि प्रेरणारूपस्य व्यापारस्य आश्रयः अस्ति। किन्तु प्राप्तां प्रथमा विभक्तिं प्रबाध्य अनेन अनुशासनेन संप्रदान संज्ञा कृता। अतः संप्रदानत्वम् उद्दिश्य या विभक्तिः भवति चतुर्थी विभक्तिः सा विभक्तिः अत्र जाता। अतः विप्राय गां प्रतिशृणोति इति पूर्वस्य कर्ता इत्यनेन इदमेव तात्पर्यम्। आशृणोति वा तदेव अग्रे कथयति। स्वयमेव ग्रन्थकारः कथयति यद् विप्रेण मह्यं देहि इति प्रवर्तितः तं प्रतिजानीते। तो विप्रेण मह्यं देहि इति प्रवर्तितः अर्थात यह कश्चन जनः यह कश्चन धनिकः धर्मबुद्ध्या गोदानाय आगतः।
यदा च सः विप्रः श्रुतवान् यद अयं धनिकः गोः दानं करिष्यति तदा सः विप्रः तस्य धनिकस्य पार्श्वे गत्वा उक्तवान् यद मह्यं देहि इति। गाम मह्यं देहि। तो गाम मह्यं देहि यद इदं वाक्यम केन प्रयुक्तम? तो विप्रेण प्रयुक्तम। अब विप्रेण प्रयुक्तम यद वाक्यम तद श्रुत्वैव तस्य विप्रस्य कृते अस्य गोः दानम अहम करिष्यामि इति धनिकेन निश्चयः कृतः इति राज्ञा निश्चयः कृतः। एवं सति प्रेरणारूपः यः व्यापारः मध्ये आगतः तस्य प्रेरणारूपस्य व्यापारस्य आश्रयः विप्रः एव। अतः तस्य संप्रदान संज्ञा तदेव कथयति यद् विप्रेण मह्यं देहीति प्रवर्तितः। कः प्रवर्तितः? धर्म बुद्ध्या गोदानाय यः धनिकः आगतवान् यः राजा आगतः सः राजा प्रवर्तितः सः धनिकः प्रवर्तितः इति प्रतिजानीते। कः जानाति? तो सः विप्रः इदं जानाति यद् यतः मया उक्तं यद् अमुम गाम मह्यं देहि इति। गाम मह्यं देहि इति। अतः मत्कृते एव अनेन धनिकेन राज्ञा वा दानं करिष्यते इति। अतः विप्रः एव प्रेरणारूपस्य व्यापारस्य आश्रयः जातः। अतः विप्रस्य संप्रदान संज्ञा तदेव प्रतिपादितं विप्रेण मह्यं देहि इति प्रवर्तितः तं प्रतिजानीते इत्यर्थः इति लिखितमत्र। अत्र हि अनेन अनुशासनेन तत्रैव संप्रदान संज्ञा भवति यत्र प्रेरितः कश्चन प्रेरितः सन् दानं करोति। प्रेरितं वाक्यं श्रुत्वा येन प्रेरितं तद कृते एव तद्दानं करोति यदा तदा एव अनेन अनुशासनेन संप्रदान संज्ञा। यदि विप्रः आगत्य भवतु कथयति सः विप्रः यद गाम मह्यं देहि, किंतु तद्वाक्यं श्रुत्वा यद येन विप्रेण प्रेरितं यद मद्कृते दानं करोतु, किंतु सः धनिकः यदि तस्य विप्रस्य कृते दानं नैव करोति चेत तदा अनेन अनुशासनेन संप्रदान संज्ञा नैव भवितुमर्हति, नैव भवति। अतः प्रत्यांगभ्यां श्रुवः पूर्वस्य कर्ता इत्यनुशासनेन तत्रैव संप्रदान संज्ञा कर्तव्या, तत्रैव चतुर्थी विभक्ति विधातव्या। यत्र हि प्रेरितः धनिकः तस्यैव अर्थात यह प्रेरकः अस्ति तस्यैव कृते यदि दानं करोति चेत तदैव संप्रदान संज्ञा विधातव्या कर्तव्या, अन्यथा संप्रदान संज्ञा न भविष्यति इति। अग्रिमं सूत्रमस्ति अनुप्रतिगृणश्च। अत्र हि अनु इत्युपसर्गः प्रति इत्युपसर्गः ग्रीध अथ च अग्रे वर्तते ग्रीश्च इति। गृणश्च अर्थात ग्री धातुरस्ति। तर्हि ग्री धातु ग्री शब्दे अयमपि एकः धातुः। अनुगृणश्च इति स्न प्रत्ययः विद्यते। गृणश्च इत्यत्र हि ग्री धातोः स्न प्रत्यय कृते सति गृणः इति रूपं साधुतां याति। एतेन किम् आयाति यद् अयं धातुः अस्ना प्रत्ययान्तः। अस्ना प्रत्ययः अस्ना विकरणं कुत्र भवति? तो अस्ना विकरणं क्रियादिभ्यः अस्ना। तो क्रियादिगण पठिताः ये धातवः सन्ति तेभ्यः धातुभ्यः क्रियादिभ्यः स्ना इत्यनुशासनेन स्ना प्रत्ययः भवति। अतः ग्री शब्दे यः धातुः विद्यते तस्य धातोः ग्रहणं नैव भवति। तुदादिगण पठितः
यह ग्री धातुः तस्य धातोः ग्रहणं न भवति किंतु स्ना इति विकर्ण निर्देशात् भगवान पाणिनिः स्ना इति गृणः इति विकर्ण निर्देशः कृतः तेन विकर्ण निर्देशेन ग्री निगरणे इति तुदादिगण पठितः यः धातुः निगरणार्थकः तुदादिगण पठितः यः ग्री धातुः तस्यैव ग्रहणं भवति गृणः इति स्ना निर्देशेन विकर्ण निर्देशेन एवं सति अनुच प्रति च अथ च इति अनुप्रति तयोः युक्तः गृणः अर्थात अनुपूर्वकः यह ग्री धातुः अथ च प्रतिपूर्वकः यह ग्री धातुः तस्य ग्री धातोः पुनः पूर्वस्य यः कर्ता तस्य संप्रदान संज्ञा यतोहि अस्मिन् अस्माकम् एकः सिद्धान्तः वर्तते वैयाकरणानां यत् सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र नैकस्मिंश्चित् एकस्मिन् स्थले यत्रापि शब्द साधुत्व संपादनाय विधि सूत्राणां यह अर्थः अपेक्षितः भवति विधिलक्षणानां यह अर्थः अपेक्षितः भवति तदर्थकरणाय पूर्वेभ्यः सूत्रेभ्यः पूर्वसूत्रेभ्यः तत्तत्पदानाम् अनुवृत्तिरागच्छति यतः अष्टाध्यायीक्रमे प्रथम अध्यायस्य चतुर्थपादस्य 40 संख्यात्मकम् इदं सूत्रं प्रत्याङ्गभ्यां श्रुवः पूर्वस्य कर्ता तदुत्तरमेव सूत्रं विद्यते अनुप्रतिगृणश्च इति अतः पूर्वस्य कर्ता इति पदद्वयस्य अनुवृत्तिरत् अस्मिन् सूत्रे आगच्छति एवं सति आभ्यां गृणातेः आभ्याम् अर्थात् आंगपूर्वकस्य अनुपूर्वकस्य अथवा प्रतिपूर्वकस्य यह निगरणार्थकः ग्री धातुः तद्धातु निष्पन्नं यत् क्रियावाचकं पदं तत्पद घटितं यद वाक्यं तस्मिन् वाक्ये यह प्रेरणा रूप व्यापाराश्रयस्य कर्ता तस्य कर्तुः संप्रदान संज्ञा भवति अनु उपसर्गकः अनु इत्युपसर्ग पूर्वकः यः ग्री धातु अथवा प्रत्युपसर्ग पूर्वको यो ग्री धातुः तद्धातु निष्पन्नं यत् साध्यारूप क्रियावाचकं पदं तत्पद घटितं यद वाक्यं तस्मिन् वाक्ये यह प्रेरणा रूप क्रियायाः प्रेरणा रूपस्य व्यापारस्य आश्रयः कर्ता तस्य कर्तुः संप्रदान संज्ञा भवति इति सूत्रस्य अर्थः तदेव लिखितं दीक्षितेन कौमुद्यां यद आभ्यां गृणातेः कारकं पूर्व व्यापारस्य कर्तृभूतम् उक्त संज्ञं स्यात् पूर्व व्यापारस्य अयम् अर्थः कुतः लभ्यते तर्हि पूर्वस्य कर्ता इति पदस्य अनुवृत्तिः पूर्वस्मिन् सूत्रे पूर्वस्य इति पदं पूर्व इति पदं व्यापार प्रेरणा रूप व्यापारार्थवाचकः अस्मिन्नपि सूत्रे अनुवृत्तं यत् पूर्वपदं तद् पूर्वपदमपि प्रेरणा रूप व्यापाराश्रयस्यैव वाचक प्रेरणा रूप व्यापारस्यैव वाचकः अत्र एकः कश्चन सिद्धान्तः भवति यं सिद्धान्तम् अहम् उपस्थापयितुम् इच्छामि यद् अनुवृत्तिः द्वेधा भवति एका शब्दानुवृत्तिः एका च अर्थानुवृत्तिः शब्दानुवृत्तेः इदं तात्पर्यं यद् यस्मात् सूत्रात् यत् पदमनुवर्तते तस्मिन् सूत्रे तद् पदस्य यः अर्थः तदर्थ विशिष्टस्य शब्दस्य यदि अनुवृत्तिरागच्छति तदा भवति अर्थानुवृत्तिः यदि च पूर्वसूत्रे पठितं यत् पदं तद् पदस्य यः अर्थः तमर्थं परित्यज्य यदि शब्दमात्रस्य अनुवृत्तिरागच्छति चेत् भवति शब्दानुवृत्तिः अत्र हि अर्थानुवृत्तिः जाता यतोहि प्रत्याङ्गभ्यां श्रुवः पूर्वस्य कर्ता इत्यस्मिन् सूत्रे पूर्वपदस्य यः प्रेरणा रूपः व्यापारः अर्थः निर्धारितः निश्चितः तदर्थ विशिष्टस्य शब्दस्य अनुवृत्तिरागच्छति
न तु अर्थम परित्यज्य शब्द मात्रस्य अनुवृत्तिः, अतः अत्र अर्थानुवृत्तिः। तो यतः अत्र अर्थानुवृत्तिः, अतः पूर्वसूत्रे यः अर्थः निर्धारितः तदर्थस्य बोधकमेव पदम् अत्र पूर्वपदं भवति। तो यतः पूर्वसूत्रे पूर्वपदं प्रेरणारूपार्थबोधकम्, अतः अस्मिन्नपि सूत्रे पूर्वपदं व्यापाररूपार्थबोधकमेव, स च व्यापारः प्रेरणात्मकः। तदेव उक्तं पूर्वव्यापारस्य कर्तृभूतम् उक्तसंज्ञं स्यात्। कर्तृभूतं कर्तृसंज्ञा कस्य भवति? तदा मया तु उक्तमेव यद् धात्वर्थप्रधानीभूत व्यापाराश्रयः यः भवति सः भवति व्याकरणे कर्तृसंज्ञकः। भवतु अन्येषां मते कृत्याश्रयत्वं कर्तृत्वं, भावनाश्रयत्वं कर्तृत्वं, किन्तु अस्मन् मते धातु उपात्त प्रधानीभूत व्यापाराश्रयः यः भवति सः एव कर्तृसंज्ञां लभते। तो कर्तृभूतम उक्त संज्ञम स्यात्, अर्थात संप्रदान संज्ञम स्यात्। अत्रापि लक्षणस्य समन्वयः कर्तव्यः। यद् कथं भवति पूर्वकर्ता इति, प्रेरणा रूपस्य व्यापारस्य कर्ता कः भवति इति। उदाहरणमस्ति होत्रे अनुगृणाति प्रतिगृणाति वा। तो ग्रंथकारः स्वयमेव उपपादयति यत् होत्रे इति, अर्थात होता इति यत् पदं विद्यते, होत्री इति पदं यद् विद्यते तस्य चतुर्थे के वचने होत्रे इति। तो होत्रिवाचकं यत् पदं, होत्रिरूपार्थस्य वाचकं यत् पदं होत्री इति, तद् होत्रिपदं कथं प्रेरणा रूपस्य व्यापारस्य आश्रयः भवति इदमेव प्रतिपादनीयम्। तर्हि स्वयमेव ग्रंथकारः दीक्षितः कौमुद्यां कथयति यद् होता प्रथमं संसति तम अध्वर्युः प्रोत्साहयति। तो होता प्रथमं संसति, हवनं करोति, द्रव्य त्यागं करोति, देवता विशेष्यम उद्दिश्य द्रव्य त्यागं करोति, किंतु अध्वर्युः तं प्रोत्साहयति। अध्वर्युजन्यः यः प्रोत्साहः तेन प्रोत्साहेन होता संसति इति। प्रोत्साहेन प्रोत्साहितः होता संसति इति। अतः अध्वर्युः या प्रेरणा दत्ता, अध्वर्युः होतुः कृते या प्रेरणा दत्ता यद् संसतु इति, तो तत् प्रयुक्तं यद् वाक्यं तद् वाक्यं श्रुत्वा तस्य संसने प्रवृत्तिर्भवति। अतः यः प्रेरणारूपः व्यापारः तस्य व्यापारस्य आश्रयः कः? होत्री इति। यतोहि तस्य प्रवृत्तिः संसने तस्य प्रवृत्तिः, होतुः संसने प्रवृत्तिः अध्वर्यु प्रोत्साह कारणेन भवति। यदि अध्वर्युः प्रोत्साहनं न क्रियते चेत् तदा तस्य प्रवृत्तिर्न जायते इति मत्वैव इदम् उदाहरणं दत्तम्। अतः प्रेरणारूपः प्रेरणात्मकः यः व्यापारः तस्य व्यापारस्य आश्रयः होता इति विद्यते। होत्रिवाचकं अर्थविशिष्टं यद् होत्रिवाचकं पदं तत्पदं विद्यते। अतः यद्यपि तस्यापि संप्रदान कर्तृसंज्ञायाः प्राप्तिर्भवति व्यापाराश्रयत्वात्, किन्तु अनेन अनुशासनेन प्राप्तां कर्तृसंज्ञां प्रबाध्य संप्रदान संज्ञा विधीयते, संप्रदान संज्ञा क्रियते। अतः तस्यापि संप्रदान संज्ञायाः जातत्वात् चतुर्थी संप्रदाने इत्यनेन सूत्रेण चतुर्थी विभक्तिः। तदेव वाक्यं प्रयुक्तं यद् होत्रे अनुगृणाति प्रतिगृणाति वा होता प्रथमं संसति तमध्वर्युः प्रोत्साहयति इत्यर्थः। अग्रिमम् अनुशासनं विद्यते यद् परिक्रयणे संप्रदानम् अन्यतरस्याम् इति अनुशासनम्।
परिक्रयणे संप्रदानम अन्यतरस्यामि तत्र क्रयणम कः भवति क्रयः कः भवति परिक्रयण इति। यदि क्रयण परिक्रयणयोर्मध्ये कः भेदः अर्थात्मकः कः भेदः तस्य भेदस्य ज्ञाने सति सूत्रार्थः स्पष्टः भविष्यति। यतो हि अग्रिमं यत् पदमति संप्रदानम अन्यतरस्यां विकल्पेन अन्यतरस्याम् अर्थात् विकल्पेन संप्रदान संज्ञा भवति किन्तु कुत्र भवति संप्रदान संज्ञायाः निमित्तं किमस्ति संप्रदान संज्ञायाः कारणं किमस्ति तर्हि कारणं प्रतिपादितं यद परिक्रयणे इति। तो परिक्रीतिः इति परिक्रयणं परिक्रीतिः इति परिक्रयणं क्रयः क्रयः यद् भवति क्रयणे इति तस्मात् धातोः यः क्रयः पदं निष्पद्यते क्रयः इति पदं निष्पद्यते तो क्रयः भवति सर्वदा कृते कश्चन जनः यद् यस्य वस्तुनः क्रयणं करोति तद व्यक्तिनिष्ठ स्वामित्व निरूपितं स्वत्वं तद स्वामित्व निरूपितं तद वस्तुनिष्ठ यद स्वत्वं तद स्वत्वं सर्वदा कृते भवति। पुनः कथयामि कश्चन जनः द्रव्यादिकं दत्वा यदा कस्यचित् वस्तुनः क्रयणं करोति तदा तद व्यक्तिनिष्ठ स्वामित्व निरूपितं यद तद वस्तुनिष्ठ यद स्वत्वं तद स्वत्वं सर्वदा कृते भवति। तद चैत्रनिष्ठ स्वामित्व निरूपितं यद तदवस्तुनिष्ठ स्वत्वं तद स्वत्व निरूपितं स्वामित्वं च चैत्रे सर्वदा कृते भवति। अयं भवति क्रयः। किन्तु परिक्रयणम् इति उक्तमत्र। परिक्रयणं किं भवति तो परिक्रयणस्य स्वयमेव परिभाषां करोति ग्रंथकारः नियतकालं भृत्या स्वीकरणं परिक्रयणं नियतकालं भृत्या स्वीकरणं परिक्रयणम् इति। अर्थात परिक्रयणं नियतकालं भृत्या स्वीकरणं वेतनादिना स्वीकरणं वेतनादिना नियतकालस्य कृते वेतनादिना नियतकालस्य कृते यदधीनीकरणं भवति तदेव परिक्रयणम्। यतो हि कश्चन जनः स्वपार्श्वे कश्चन जनः स्वपार्श्वे किंकरं सेवकं मम पार्श्वे सेवकं भवतु इति अनुचरः भवतु इति सहायः भवतु इति यदि इच्छा अस्ति तदा तस्य कृते मासे यद मूल्यं निर्धारितं यदा तदा निर्धारितं मूल्यं दत्वा अनुचर रूपेण सह कस्यचित् जनस्य पार्श्वे सह कार्यं करोति। किन्तु यदा वेतनादिकं न दीयते तदा सह कार्यं न करोति। एवंच परिक्रयणं यद् भवति तद् परिक्रयणं नियत कालस्य कृते भवति। परिक्रयणं यद् भवति येन जनेन परिक्रयणं कृतं नियत कालं वेतनादिकं दत्वा स्वीकरणं कृतं भवतु तद् कालस्य कृते तद् व्यक्तिनिष्ठ स्वामित्व निरूपितं स्वत्वं भवतु किन्तु तद् स्वत्वं नियत कालस्य कृते विद्यते। यदा कश्चन जनः क्रयं करोति तो यस्य वस्तुनः क्रयणं करोति तद् वस्तुनिष्ठं यद् स्वत्वं तद् स्वत्वनिरूपितं स्वामित्वं सर्वदा कृते भवति। किन्तु परिक्रयण स्थले स्वामित्व तद भृत्यनिष्ठ स्वत्वनिरूपितं धनिकनिष्ठं यद् स्वामित्वं तद् स्वामित्वं सर्वदा कृते न भवति। अयमेव भेदः क्रयण परिक्रयणयोर्मध्ये।
यतः अनेन अनुशासनेन परिक्रयणे एव संप्रदान संज्ञां करोति न तु क्रयणे। अतएव उक्तम यद नियत कालम भृत्या स्वीकरणम परिक्रयणम। यतः एतस्मात् सूत्रात् पूर्वं सूत्रं विद्यते अष्टाध्यायी क्रमे साधकतमम करणमिति। अतः संपूर्णस्य सूत्रस्य अनुवृत्तिः अस्मिन् सूत्रे आगच्छति साधकतमम करणमिति सूत्रस्य। तो परिक्रयणे इत्यस्य अर्थ संपादनानन्तरं परिक्रयणे इति पदजन्यः अर्थः कः इति प्रतिपादनानन्तरं अग्रिमे अर्थं परिष्करोति। अर्थं लिखति ग्रंथकारः यत् तस्मिन् साधकतमम कारकं। तस्मिन् अर्थात् परिक्रयणे साधकतमम कारकं। यद परिक्रयणे साधकतमम कारकं संप्रदान संज्ञम अन्नतरस्यां वा स्यात् वा भवति। तो साधकतमम यद्यपि मया प्रतिपादितमेव यदा साधकतमम करणम इति सूत्रं पाठितवान्, तथापि यद्व्यापारानन्तरं यद्व्यापाराव्यवहितोत्तर क्रिया निष्पत्तिः तद्भवति साधकतमम्। यद्व्यापारानन्तरं क्रिया यद्व्यापाराव्यवहितोत्तर क्रिया निष्पत्तिः भवति तत्कारकमेव साधक तस्मिन् कारके एव साधकतमत्वं तिष्ठति। यथा रामः बाणेन वालिनं जघान इत्यत्र स्थले रामः अपि अस्ति बाणः अपि अस्ति भवतु च बाली, किन्तु प्राणवियोगात्मिकाया क्रिया तत्र यद्व्यापाराव्यवहितोत्तर क्रिया निष्पत्ति क्रियापदेन तत्र फलं ग्राह्यम्। एवं सति रामस्य सत्त्वे बाणस्य सत्त्वेपि अव्यवहितोत्तर यद्व्यापाराव्यवहितोत्तर प्राणवियोगात्मिका क्रियायाः निष्पत्तिः प्राणवियोगात्मकं यत् फलं तस्य फलस्य निष्पत्तिः बाणव्यापारानन्तरम्। बाणस्य अयमेव व्यापारः यत् वालिना सह बाणस्य संयोगः भवति। करोतु सरसन्धानं रामः, किन्तु यावत् वालिना सह रामेण अनुसन्धीयमानः यः बाणः तस्य बाणस्य यदि संयोगः न भवति वालिना सह तदा प्राणवियोगात्मिकायाः क्रियायाः निष्पत्तिर्नैव जायते। एवं सति यद्व्यापाराव्यवहितोत्तर क्रिया निष्पत्तिः तदेव प्रकृष्टत्वं तदेव साधकतमत्वम्। एवं सति परिक्रयणं तस्मिन् साधकतमम कारकं संप्रदान संज्ञं वा भवति। तो तस्मिन् अर्थात् परिक्रयणे साधकतमं यत् कारकं, तो परिक्रयणे साधकतमत्वं कुत्र भवति? परिक्रयणस्य उत्कृष्टतमं साधनं किमस्ति? तर्हि परिक्रयणस्य उत्कृष्टतमं साधनमस्ति द्रव्यं। यस्य पार्श्वे द्रव्यं नास्ति, रूप्यकादिकं नास्ति, तदा भवतु तद अंतःकरणे नाना इच्छा नाना इच्छा भवति तस्य अंतःकरणे यदहं इदं वस्तु वाञ्छामि किन्तु न हि तत्र वाञ्छा मात्रेण इच्छा मात्रेण सिद्ध्यति कार्यं। यदा द्रव्यं भवति पार्श्वे तदा द्रव्यं दत्वा यद वस्तु अभीप्स्यति यद वस्तु ईप्सति तस्य वस्तुनः क्रयणं करोति। तर्हि ते उक्तं सताय परिक्रीतः, सताय अथवा सतेन वा परिक्रीतः। तर्हि सत् शब्दः अत्र द्रव्यवाचकं पदं शतरूप्यकाणाम् इति अर्थः विद्यते सत्पदस्य। अतः सताय देवदत्तः सताय परिक्रीतः परिक्रयणस्य साधकतमं कारकं परिक्रयणस्य प्रकृष्टत्वं कारकं विद्यते सते इति। अतः सतानि इत्यत्र अतः सत्पदस्य संप्रदान संज्ञा। यदा च सत्पदस्य संप्रदान संज्ञा
तदा चतुर्थी यदा च विकल्पेन यतः संप्रदान संज्ञा भवति अनेन अनुशासनेन यदा च न संप्रदान संज्ञा तदा यतः परिक्रयणे हेतुः विद्यते सतपदम हेतुः विद्यते हेतुत्व नामत्र फल साधन योग्यः पदार्थः तो फलमत्र किम अस्ति परिक्रयणमेव फलम भृत्यस्य परिक्रयणमेव फलम तस्य फलस्य साधकता विद्यते तद फल निष्पादकता विद्यते सत इत्यत्र अतः सतपदस्य तृतीय हेतु इत्यनेन सूत्रेण तृतीया सतेन सता एव परिकृता। इदानीं नाना वार्तिकानि आगच्छन्ति तेषां वार्तिकानाम् अहं व्याख्यानं करोमि। तत्र प्रथमं वार्तिकं विद्यते तादर्थे चतुर्थी वाच्या। अष्टाध्यायी क्रमे इमानि सर्वाणि वार्तिकानि चतुर्थी संप्रदाने इत्यस्मिन् सूत्रे पठितानि। इमानि च वार्तिकानि यानि च वार्तिकानि अत्र सन्ति तादर्थे चतुर्थी वाच्या क्लिपि संपद्यमाने च अथ च उत्पातेन ज्ञापिते च हिति योगे च इमानि सर्वाण्यपि अनुशासनानि चतुर्थी अष्टाध्यायी क्रमे चतुर्थी संप्रदाने इत्यस्मिन् अनुशासने पठितानि सन्ति। अतः तादर्थे इत्यनेन तत्पदेन चतुर्थ्याः स्मरणं भवति, चतुर्थ्याः ग्रहणं भवति। यतोहि सर्वनाम शब्दः पूर्वस्य परामर्शकाः भवति। सर्वनाम शब्दाः पूर्वस्य परामर्शकाः भवन्ति। अतः अत्र तत्पदेन चतुर्थ्याः परामर्शः क्रियते। एवं सति तस्य अर्थः तदर्थः, तदर्थस्य भावः तादर्थ्यम् अथवा तस्मै इदं तदर्थं, तस्मै इदं तदर्थं, तदर्थस्य भावः तादर्थ्यम्। तो तस्मिन् तादर्थे, तादर्थे चतुर्थी वाच्या, तादर्थे चतुर्थी वक्तव्या। विचारणीयम् एतावत् पर्यन्तं कारक विभक्तीनां प्रतिपादनमासीत्। ग्रंथकारेण कर्मणायम विप्रैति ससंप्रदानम इत्यनुशासनातारभ्य परिक्रयणे संप्रदानमन्नतरस्याम अनुशासनम यावत् कारक विभक्तीनां प्रतिपादनं कारक विभक्तीनां व्याख्यानं कृतम्। इदानीम् उपपद विभक्तीनां प्रसंगः आगतः। अतः यतः कानिचित् अनुशासनानि सन्ति यैः अनुशासनैः साक्षात् चतुर्थी विभक्तीनां चतुर्थी विभक्तेः विधानं कुर्वन्ति। अतएव चतुर्थी संप्रदाने इत्यस्मिन् अनुशासने पठितान्यपि अनुशासनानि व्याख्याक्रमे उपपद विभक्ति प्रसंगे दीक्षितः व्याख्यानं करोति एतेषाम् अनुशासनानां। तत्र हि तो यथा मया उक्तं तादर्थे चतुर्थी वाच्या, तो तस्मै इदं तदर्थं, तस्य भावः, तदर्थस्य भावः तादर्थ्यं, तस्मिन् तादर्थे। तो तस्मै अर्थात कार्याय, तस्मै इति पदं, तस्मै इदं कार्याय इदं अर्थं प्रयोजनम्, अर्थः प्रयोजनम्। पुनः से प्रत्ययः तर्हि कृत्तद्धित समासेभ्यः संबंधाभिधानं भाव प्रत्ययेन कृत्तद्धित समासेभ्यः संबंधाभिधानं भाव प्रत्ययेनिति सिद्धान्तात् तदर्थ शब्दात् यह स्यै प्रत्ययः निष्पन्नः स्यै प्रत्ययः जातः तस्य स्यै प्रत्ययस्य संबंधः अर्थः। तो तदर्थ शब्दस्य कः अर्थः? तो तस्मै
कार्याय इदम तदर्थम, तदर्थम अर्थात कारणम। तो कार्य कारणम, तो कारणंच यद किंचित कार्यता निरूपिता निरूपितमेव कारणं भवति। अतः कार्य कारण मध्ययोः संबंधस्य बोधकः अत्र से प्रत्ययः। स च संबंधः उपकार्य उपकारक भाव रूपः। एवंच उपकार्य उपकारक भावयोर्मध्ये यह उपकारकः यह उपकार्यः तस्मिन् उपकार्यः तस्मिन् चतुर्थी विभक्ति, तस्मिन् उपकार्ये चतुर्थी विभक्ति भवति। अर्थात संबंधस्य यह प्रतियोगी तद प्रतियोगी वाचकात् प्रातिपदिकात् एव चतुर्थी विभक्ति भवति। उपकार्यता च क्वचित् साक्षादपि भवति, क्वचित् परंपरयापि भवति। अतः यत्र साक्षात् उपकार्यता विद्यते, यत्र साक्षात् उपकार्यत्वं तत्रापि चतुर्थी, यत्र च परंपरया उपकार्यत्वं तत्रापि चतुर्थी विभक्ति भवति। अतः अतएव अस्य उदाहरणं दत्तं, मुक्तये हरिं भजति। भवतु मुक्तये हरिं भजति एतदतिरिक्तम् अन्यानि उदाहरणानि न सन्ति कौमुद्यां, किन्तु ब्राह्मणाय दधि इत्यादि नाना उदाहरणानि सन्ति अस्य वाक्यस्य। यूपाय दारु, कुंडलाय हिरण्यम, रंधनाय स्थाली इत्यादि। तो तत्र उपकार्य उपकारक भावः यतः मया उक्तं यद उपकार्यत्वं कुत्रचित् साक्षात् विद्यते, कुत्रचित् च उपकार्यत्वं परंपरया विद्यते। यत्र साक्षात् उपकार्यता तत्रापि संबंध प्रतियोगिवाचकात् प्रातिपदिकात् चतुर्थी, यत्र च परंपरया उपकार्यता तत्रापि तत्संबंध प्रतियोगिवाचकात् प्रातिपदिकात् चतुर्थी विभक्ति। हरि मुक्तये हरिं भजति, देवदत्तः मुक्तये हरिं भजति। तत्र या भजन क्रिया प्रीत्यनुकूलो व्यापारः, तेन व्यापारेण जन्यः कः अस्ति, तेन व्यापारेण जन्यः अस्ति कः मुक्ति। या यदि मुक्ति भजनयोर्मध्ये जन्यजनक भावः स्वीक्रियते तदा मुक्तौ अनित्यत्वम् आगमिष्यति। अतः इदमेव वक्तव्यं यद् उपकार्यत्वम् अस्ति। तो भजन क्रिया निष्ठा या उपकार्यता, तादृश उपकार्यता निरूपिता, भजन क्रिया निष्ठा या उपकारकता उपकारकत्वं, तादृश उपकारकत्व निष्ठा उपकार्यत्वं मुक्ति मुक्तौ इत्यद् विद्यते। अतः मुक्तिपदा तत्र साक्षात् चतुर्थी विभक्ति मुक्तये हरिं भजति। अत्र केचन कथयन्ति यद प्रकृति विकृति भावे एव अनेन अनुशासनेन चतुर्थी विभक्ति, यथा यूपाय दारु इति। किंतु यदि प्रकृति विकृति भावे एव जन्यजनक भावे एव चतुर्थ्याः अनुशासनं क्रियते अनेन अनुशासनेन, तदा मुक्तये हरिं भजति अथवा सुवर्णाय अथवा कुंडलाय हिरण्यम या यूपाय दारु इत्यत्र तु चतुर्थी भविष्यति। किंतु ब्राह्मणाय दधि अत्र चतुर्थी अनेन अनुशासनेन नैव भविष्यति। यतोहि ब्राह्मणाय दधि इत्यत्र दधि ब्राह्मणस्य सुखकरं विद्यते। दधना सुखम उत्पद भोजन काले यदा दधि प्राप्ति तदा सौकर्यम सुखानुभूति भवति। अतः तत्र ब्राह्मण दधनोर्मध्ये दधि ब्राह्मणयोर्मध्ये प्रकृति विकृति भावः नास्ति।
जन्य जनक भावः नास्ति। अतः यदि तादर्थे चतुर्थी वाच्या इति वार्तिकस्य प्रवृत्तिः इत्यनुशासनस्य प्रवृत्तिः यदि प्रकृति विकृति भावे जन्य जनक भावे एव स्वीकरिष्यते चेत तदा युपायदारु मुक्तये हरिं भजति इत्यादि स्थले चतुर्थ्याः उपपादन सत्त्वेपि ब्राह्मणाय दधि इत्यादि स्थले चतुर्थ्याः उपपादनं नैव भविष्यति, चतुर्थ्याः विधानं नैव अनेन अनुशासनेन भविष्यति। अतः अत्र उपकारी उपकारक भावः स्वीकर्तव्यः। स च उपकारी उपकारक भावः साक्षात् स्यात् परंपरया वा स्यात् इति अन्या कथा। द्वितीयम् अनुशासनमागच्छति वार्तिक रूपेण कृपि संपद्यमाने च। अत्र चकार कृपि संपद्यमाने च। कृपि कः भवति संपद्यमाने, तो संपद्यमान शब्दस्य निष्पत्तिः कथं? संपद्यमान पदजन्यः अर्थः कः? यदि अस्माभिर्ज्ञास्यते चेत् अस्माभिर्ज्ञायते चेत् तदा अवश्यमेव अनुशासनार्थस्य स्पष्ट प्रतीतिर्भविष्यति। एवं सति संपत्तिः उत्पत्तिः एवं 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 ही क्लृप्त्यर्थक धातु योगे, क्लृप्त्यर्थक धातु योगे अर्थात क्लृप्त्यर्थकः यह धातु तद्धातु निष्पन्नं यद साध्या रूप क्रिया वाचकं पदम तत्पद घटितं यद वाक्यं तस्मिन् वाक्ये उत्पद्यमानार्थे चतुर्थ वर्तमानात् उत्पद्यमानार्थे वर्तमानात् प्रातिपदिकात् चतुर्थी विभक्तिर्भवति। उदाहरणमस्ति भक्ति ज्ञानाय कल्प्यते संपद्यते जायते इति क्रियात्रयं दत्तमत्र। भक्ति ज्ञानाय कल्पते इति कल्पते इति एका क्रिया, संपद्यते इति एका क्रिया, जायते इति एका क्रिया। दीक्षितेन क्रियात्रयस्य प्रयोगः कृतः इत्यदपि रहस्यं विद्यते। यतो हि सामान्येन प्रतिभाति सामान्येन प्रतीयते यद दीक्षितेन या सिद्धांत कौमुदी लिखिता सा अतीव कठिना नास्ति, मनोरमा कठिना अस्ति। शेखरात्मकः ग्रन्थः, शेखर नाम्नः ग्रन्थः अतीव काठिन्यं वर्तते, नाम्ने ग्रन्थे काठिन्यं वर्तते, किन्तु इदं नास्ति। सिद्धांत कौमुद्यामपि दीक्षितेन याः पंक्तिः लिखिता, याश्च पंक्तिः लिखिता तासां पंक्तीनामपि महद रहस्यं विद्यते। यदि कृप संपद्यमाने च इत्यनुशासनस्य इति वार्तिक रूपस्य अनुशासनस्य अयमेव अर्थः यदि क्लृप्तिः संपत्तिः संपत्तिः उत्पत्तिः तत् एवं सति क्लृप्त्यर्थक धातु योगे उत्पद्यमाने अर्थे विद्यमानात् प्रातिपदिकात् चतुर्थी विभक्तिः तदा एकस्यैव क्रियावाचकस्य पदस्य प्रयोगं कुरु। किमर्थं पदत्रयं क्रियावाचकं पदत्रयं किमर्थं प्रयोगः क्रियते? संपद्यते कल्पते संपद्यते जायते इति अस्ति किमपि रहस्यं। तदहं यथा अहं जानामि तथा अहं कथयिष्यामि, किन्तु पूर्वम् अस्मिन् वाक्ये समन्वयः कथं भवति लक्षणस्य, लक्षणार्थस्य वार्तिकार्थस्य च, लक्षणरूपस्य लक्षणरूपवार्तिकार्थस्य च समन्वयः कथं भवति इति पूर्वं समन्वयः क्रियते, अनन्तरं क्रियात्रयस्य प्रयोगकरणस्य किं तात्पर्यम् इति अहं कथयिष्यामि। तो भक्ति ज्ञानाय कल्पते तर्हि क्लृप्ति संपत्तिः इति उत्पत्तिः, संपत्तिः इत्यस्य उत्पत्तिः। अत्र हि क्लृप्त्यर्थक धातुः, क्लृप्त्यर्थक उत्पत्त्यर्थक धातुः विद्यते कल्पते इति। कल्प धातुः उत्पत्त्यर्थकः। तत्र उत्पद्यमानः उत्पद्यमानार्थः कः? ज्ञान इति। अर्थात भक्ति एव
ज्ञान रूपेण भक्ति एव ज्ञान रूपेण परिवर्तिता भवति। कल्पते, जनाः कथयन्ति अहम इदं कल्पयामि, अहम इदम अयं कल्पते। तो भक्ति ज्ञानाय कल्पते अर्थात उत्पत्ति ही एवं च भक्ति एव ज्ञान रूपेण उत्पद्यते। भक्ति एव ज्ञान रूपेण भक्तेः एव ज्ञान रूपेण विपरिणामः भवति, परिणामः भवति। अतः अतएव उक्तम ज्ञानमीक्षेत संकरात्। ज्ञानमीक्षेत संकरात्। संकरात् इत्यत्र संकरात् इत्यत्र या पंचमी सा पंचमी लेब लोपे कर्मणि च इत्यनुशासनस्य स्वीकर्तव्या। अर्थात संकरम उद्दिश्य भक्तेः विधानं कर्तव्यं, सा च भक्तिः ज्ञान रूपेण परिवर्तिता भविष्यति। ज्ञानमीक्षेत संकरात् इति। तो भक्ति ज्ञानाय कल्पते, कल्पते अर्थात उत्पद्यते, उत्पद्यते अर्थात परिणमते, जायते, जायते इत्यत्र जनि प्रादुर्भावे, जनि प्रादुर्भावे। उत्पत्ति प्रादुर्भावयोर मध्ये अस्ति कश्चन भेदः। यस्य उत्पत्तिर्भवति तस्य नाशः अपि भवति। जातस्य ध्रुवो मृत्युः, मृत्युर्जन्म ध्रुवस्य च। तो यस्य उत्पत्तिः भवति तस्य नाशः अपि भवति, किन्तु यस्य प्रादुर्भावः भवति न कदापि तस्य नाशः। अतः भक्त्या उत्पद्यमानं यद् ज्ञानं, भक्त्या जायमानं यद् ज्ञानं, तस्य ज्ञानस्य नाशः कदापि न भवति। एवं सति अत्र परिणामः आगतः। परिणामेन इत्यत्र परिणामेन इत्यत्र हि कदाचित् प्रकृति विकृत्योः अभेद विवक्षा भवति, क्वचिच्च प्रकृति विकृत्योः भेद विवक्षा भवति। यत्र उत्पत्तिः जायते तत्र कार्य कारण भावे भेदः, यत्र च प्रादुर्भावः जायते तत्र कार्य कारणयोर्मध्ये भेदः नास्ति। इदमेव प्रतिपादयितुं क्रियात्रयम् उक्तम्। यद् संपद्यते, कल्पते, संपद्यते, जायते। जायते इत्यनेन जनि जायते इति क्रियावाचकं पदं जनि प्रादुर्भावे इत्यस्मात् अस्य धातोः विद्यते इदं क्रियावाचकं पदम्। अतः यदा कार्यकारणयोः प्रकृति विकृत्योः यदा भेदः तदा कार्यकारणभावः यदा भेदः अर्थात कार्यकारणयोर्मध्ये यदा भेदः तदा उत्पद्यते, संपद्यते। किन्तु यदा कारणमपि सत् कार्यमपि सत् कार्यकारणयोर्मध्ये भेदः नास्ति, अभेदः विद्यते, तदा न उत्पद्यते किन्तु जायते, अर्थात प्रादुर्भावः भवति। अतएव उक्तं यद भक्ति ज्ञानाय कल्पते संपद्यते जायते इति। अग्रिमम् अनुशासनमस्ति उत्पातेन ज्ञापिते च। कः भवति उत्पातः? जगदीश प्रसाद तिवारी महोदयाः, जगदीश नारायण तिवारी महोदयाः भवन्तः शृण्वन्ति इदानीं माम्। उत्पातः कः भवति? तो उत्पातः प्राणिनां शुभाशुभ सूचकः भूत विकारः उत्पातः इति। प्राणिनां शुभाशुभयोः सूचकः यः भूत विकारः सः भूत विकारः उत्पातः। तो प्राणिनां शुभाशुभ सूचकः यः भूत विकारः सः भूतः उत्पत्तिः। अर्थात उत्पत्तिमत पदार्थेन उत्पत्तिमत पदार्थैः
यह शुभाशुभ यस्य शुभाशुभयोः सूचना भवति सह एव भवति उत्पातः। यथा झंझावातः आगच्छति, अतिवृष्टिः भवति, नानाविधाः उत्पाताः भवन्ति। तदेव संक्षेपरूपेण कथितं यद् प्राणिनां शुभाशुभ सूचकः प्राणिनां शुभाशुभयोः सूचकः यः भूत विकारः सः उत्पातः। तद् ज्ञापिते तस्य ज्ञापनम् येन भवति। शुभाशुभ सूचकः यः भूत विकारः प्राणिनां शुभाशुभयोः सूचकः यः भूत विकारः तस्य यः ज्ञापकः भूत विकारनिष्ठ ज्ञाप्यता निरूपिता ज्ञापकता यत्र विद्यते तस्मिन् ज्ञापके एव चतुर्थी विभक्तिः भवति। यथा उदाहरणं दत्तं वाताय कपिला विद्युत्। तो वाताय कपिला विद्युत् इत्यत्र ही यह वातः विद्यते, सह वातः शुभाशुभ सूचकः यः कपिला विद्युत् भवन्तः जानन्ति एव यद् विद्युत् का भवति। यदि विद्युत् पातः भवति, पूर्वकाले तु न तादृशः प्रचारः आसीत्, किन्तु इदानीं संचारमाध्यमस्य प्रभावात् त्वरितमेव सूचना प्राप्यते यदत्र विद्युत्पातः जातः, येन विद्युत्पातेन एतेषां जनानां मृत्युः अभवत्, एतेषां जनानां मृत्युः जाता। एवं सति कपिला विद्युतः अपि अनेके भेदाः भवन्ति। एकं वाक्यं विद्यते अमरकोशस्य यद् वाताय कपिला विद्युत् आतपायाति लोहिनी पीता वर्षाय विज्ञेया दुर्भिक्षाय सीता भवेत् इति। एवमेव कपिः शास्त्री सुश्यामे स्त्री माधव्यां सिंहके पुमान् श्री रेणुकायां कपिला वर्णेन कुक्कुरे मुनौ अनले वासुदेवे च कपिलः परिकीर्तितः। तो अस्मिन् अमरकोश वाक्ये विद्युतः ये भेदाः सन्ति तेषां भेदानां प्रतिपादनं कृतम्। तो कपिला नाम्नी कपिला गुण विशिष्टा एका विद्युत् भवति, यस्याः विद्युतः पातेन जनानां मृत्युः भवितुमर्हति। यदि तस्य प्रभावे तस्य प्रभावाभ्यन्तरे आगच्छन्ति जनाः तदा तेषां हानिः भवति। तस्य ज्ञापकः कः? तस्य ज्ञापकः वातः। यदा महान् झंझावातः आगच्छति, महान् झंझावातः आगच्छति, जनाः पश्यन्ति, तदा अनुमानं कुर्वन्ति जनाः यद् भवितुं शक्नोति विद्युत्पातः इति। अतः तस्य ज्ञापकः वातपदं विद्यते। अतः तद् ज्ञापकात् वातपदात् अत्र चतुर्थी वाताय कपिला विद्युत्। हित योगे च हित पदार्थेन सह यस्य प्रातिपदिकार्थस्य सम्बन्धः तस्मिन् प्रातिपदिकेपि चतुर्थी विभक्तिः भवति। हिति तदर्थमेव उक्तम् इदम् अनुशासनं हित योगे च। उदाहरणं दत्तं ब्राह्मणाय हितमिति। चतुर्थी तदर्थार्थ बलहित सुखरक्षितैः इत्यनुशासनेन हित शब्देन सह चतुर्थ्यन्तस्य सुबन्तस्य समासः विधीयते। यदि हित योगे चतुर्थी न स्यात् तदा चतुर्थ्यन्तं सुबन्तम् उद्दिश्य
विधीयमानः यः समासः तस्य समासस्य वैयर्थ्यापत्तिः स्यात् अतः तद्ज्ञापकादेव हिति योगे चतुर्थी विभक्ति ही जायते तदेव वार्तिक कारणे लिखितम् हिति योगे चतुर्थी ब्राह्मणाय हितम् इति। अग्रिमम् अनुशासनं विद्यते क्रियार्थो पदस्य च कर्मणि स्थानिनः। अग्रिमम् अनुशासनं किमस्ति? क्रियार्थोपपदस्य च कर्मणि स्थानिनः। क्रियायाः अर्थः क्रियार्थः उपपदस्य च क्रियार्थोपपदस्य इत्येकं पदं च इति द्वितीयं पदं कर्मणि इति सप्तम्यन्तं पदं स्थानिनः इति षष्ठ्यन्तं चतुर्थं पदम्। स्थानिनः इति पदस्य अर्थः भवति स्थानिनः इति स्थानी इति पदस्य व्याकरण निकाये प्रसिद्धः अर्थः प्रयुज्यमानः अथवा अप्रयुज्यमानः। तो स्थानी पदमत्र प्रयुज्यमान रूपार्थस्य बोधकम् अथवा अप्रयुज्यमान रूपार्थस्य बोधकम् इति प्रयुज्या प्रयुज्यमानयोः अर्थयोः बोधकं पदम् स्थानी इति पदम्। कर्मणि इति तो कर्मवाचकात् अर्थात कर्मणि चतुर्थी विभक्ति भवति। अतः कर्मणि पदस्य अर्थः भवति ज्ञातः। यत् पदम् अवशिष्टम् अस्ति यत् क्रियार्थोपपदस्य च इदमेव पदं व्याख्यानम् अपेक्षते। क्रियार्थः इत्यस्य कः अर्थः? उपपदस्य इत्यस्य च कः अर्थः? यतोहि तत्रोपपदं सप्तमी स्थम् इत्यनेन सूत्रेण उपपद संज्ञा भवति। किमत्र? यत् पारिभाषिकम् उपपदं तत् पारिभाषिकम् उपपदं विद्यते अथवा उपपदत्वेन उपसमीपे उच्चरितं पदम् उपपदम् अन्यः उपपद पदेन पारिभाषिकातिरिक्तः अन्यः कश्चन अर्थः गृह्यते इति व्याख्यानम्। अतः व्याख्यानम् अपेक्षते। क्रियार्थः इत्यस्य किं तात्पर्यम्? क्रियार्थः इति पदस्य किं तात्पर्यम्? तो क्रियार्थः इत्यत्र हि अर्थः प्रयोजनम्। क्रियायाः अर्थः क्रियार्थः अर्थात क्रियायाः प्रयोजनम्। तो क्रियायाः प्रयोजनम् इति क्रियार्थ पदस्य अर्थः। उपपदस्य यदि उपपद संज्ञा क्रियते तो उपपदे उपसमीपे चरितं पदं तर्हि उपपदत्वं कथं संभवति? अर्थे उपपदत्वं कथं संभवति? अतः अत्र विशेषवाचकं क्रियावाचकं पदमपि अत्र क्रियावाचकस्य पदस्यापि अत्र अध्याहारः कर्तव्यः। यतोहि यः अर्थः दीक्षितेन लिखितः अस्मिन् सूत्रे यद् क्रियार्थः क्रिया उपपदं यस्य, तो क्रियार्थः क्रिया उपपदं यस्य अयमर्थः सूत्राक्षरैः तु न लभ्यते। अतः एतदर्थ संपादनाय येन अर्थेन येन लक्षणार्थेन कस्यचित् वाक्यस्य साधुता स्यात् तदर्थम् अवश्यमेव अनुवृत्तिः अध्याहारस्य यदि आवश्यकता अनुवृत्तेः अध्याहारस्य च यदि आवश्यकता भवति चेत् कर्तव्या। अतः अत्र क्रियायाः अपि भवतु सूत्रे क्रिया इति पदं पठितमस्ति, तथापि अर्थसम्पादनाय द्वितीयस्य क्रियावाचकस्य पदस्य अध्याहारः कर्तव्यः भवति। अतः अध्याहारः क्रियते। एवं सति उपपदमत्र कुत उपपदेनत्र किम् आगतं? यदा द्वितीयस्य क्रियापदस्य अध्याहारः क्रियते तदा अर्थः कः भविष्यति? क्रियार्थः क्रिया इति। तो क्रियार्थः क्रिया इति अर्थः जातः यद् क्रियार्थः इत्यस्य। तर्हि क्रिया एव उपपदे संभवति।
पारिभाषिकं यद् उपपदं भवति तत्रोपपदं सप्तमी स्थम इत्यत्र तस् यतो हि तत्र पद पदेन पद्यते बोध्यते अर्थः गम्यते इति सक्तं पदमिति गृह्यते। एवञ्च अत्र पारिभाषिकत्वं यद् उपपदत्वं विद्यते तद् उपपदत्वं न संभवति। यतो हि अत्र क्रियायाः अध्याहारः क्रियते यतः अतः क्रिया एव उपपदे भविष्यति, अन्यत् किमपि पदम् उपपदे नैव भविष्यति। अतो अत्र पारिभाषिकत्वम् उपपदत्वं नैव स्वीकर्तव्यं क्रिया द्वितीय क्रियावाचकस्य पदस्य अध्याहारात्। एवं सति क्रियार्था क्रिया उपपदं यस्य तस्य क्रियार्था क्रिया उपपदं यस्य तस्य अस्थानी पदस्य यथा मया अर्थः उक्तः यद् प्रयुज्यमानः अप्रयुज्यमानः इति व्याकरणनिकाये प्रसिद्धः तस्य अस्थानिनः अर्थात् अस्थानिनः इति पदस्य विवरणं लिख्यते अप्रयुज्यमानस्य तुमुनः कर्मणि अर्थात् यस्माद् धातोः तुमुन प्रत्ययः क्रियते तद्धात्वर्थ क्रिया निरूपितं यद् कर्मत्वं तस्मिन् कर्मणि चतुर्थी विभक्ति भवति। यतः तुमुन प्रत्ययः यस्माद् धातोः क्रियते तद्धात्वर्थ क्रिया निरूपितं यद् कर्मत्वं तस्मिन् कर्मणि चतुर्थी विभक्ति अनेन सूत्रेण क्रियते। तुमुन प्रत्ययः क्रियार्थायां क्रियायाम् एव भवति। यतो तुमुन नबुलौ क्रियार्थायां क्रियायां तत्र क्रियाद्वयं विद्यते। क्रियार्थायाम् इत्येकं पदं क्रियायाम् इति द्वितीयं पदं। तो यतः अस्मिन् सूत्रे क्रियायाः पदस्य अध्याहारः क्रियते क्रियावाचकं द्वितीयं पदम् अध्याह्रियते अतः तुमुनणबुलौ क्रियार्थायां क्रियायाम् इति सूत्रस्य प्रवेशः भवति इति सूत्रस्य उपस्थितिर्भवति। यतो हि क्रियार्था क्रिया उपपदा कुत्र भवति यत्र तुमुन प्रत्ययः कर्तव्यः यत्र च णबुल प्रत्ययः कर्तव्यः तत्रैव क्रियार्था क्रिया उपपदे भवति, अन्यत्र कुत्रापि क्रियार्था क्रिया उपपदे नैव भवति। एवं सति निष्कर्षः अयमागतः। एवं सति इदं फलति यद् तुमुनः इति सूत्रे अस्मिन् क्रियार्थोपदस्य च कर्मणे स्थानिनः इत्यस्मिन् सूत्रे कर्मणि पदं विद्यते स्थानिनः पदं विद्यते, किन्तु यस्माद् धातुः तुमुन प्रत्ययः कर्तव्यः तत्तुमुन प्रत्ययस्य प्रकृतिभूतः यः धातुः तद्धात्वर्थ क्रिया निरूपितं यद् कर्मत्वं तस्मिन् कर्मणि चतुर्थी विभक्तिः विधातव्या तस्मिन् कर्मणि चतुर्थी विभक्तिः कर्तव्या। तुमुन प्रत्ययस्य लाभः कथं जातम्, कथं भवति तुमुन प्रत्ययस्य लाभः? यतो हि सूत्रे तु न पठितं, नापि अनुवृत्तिरागच्छति कुतः अपि। अतः यतः द्वितीयस्य क्रियापदस्य अध्याहारः भवति तः क्रियार्था क्रिया इत्यर्थः। क्रियार्थायां क्रियायां तु तुमुन प्रत्ययः एव णबुल प्रत्ययः एव। अतएव उक्तं विवरणे वृत्तौ च यद् तुमुनः कर्मणि इति, अर्थात तुमुन प्रत्ययस्य प्रकृतिभूतः यः धातु तद्धात्वर्थ क्रिया निरूपितं यद् कर्मत्वं तस्मिन् कर्मणि चतुर्थी विभक्तिः भवति। उदाहरणं ददाति यद् फलेभ्यः याति। फलेभ्यो याति इत्यत्र फलानि आहर्तुं याति। अत्र हि क्रियाद्वयम्, एका क्रिया आहरणक्रिया, द्वितीया च क्रिया यानक्रिया। अत्र इदमपि अत्र चिन्तनीयं यदत्र मुख्या क्रिया का अस्ति। आहरणक्रिया मुख्या क्रिया, यानक्रिया वा मुख्या क्रिया। फल कर्मक आहरण करणाय यानं भवति, यानक्रिया भवति, अथवा यानक्रियायाः कृते फलाहरणं भवति। किन्तु अत्र मुख्या क्रिया
यह या क्रिया न प्रयुक्ता वर्तते वाक्ये आहरण क्रिया सा आहरण क्रिया एव मुख्या क्रिया विद्यते। यतो हि फल कर्मक आहरण करणाय एव फल कर्मक आहरणाय एव यान क्रिया विधीयते, न तु यान क्रियायाः कृते यान क्रियायाः उद्देश्यं फलाहरणं नास्ति, किन्तु फलाहरणम् उद्दिश्य फल प्राप्तुम् उद्दिश्य यान क्रिया विधीयते। अतो अत्र मुख्या क्रिया अस्ति आहरण क्रिया। ताम आहरण क्रियाम् उद्दिश्य विधीयते यान क्रिया, अतः क्रियार्था क्रिया क्रियायाः कृते या क्रिया क्रियते या आहरण क्रिया तस्याः क्रियायाः कृते द्वितीया क्रिया विधीयते यान क्रिया। अतः आहर्तुम् इत्यत्र आहरण या क्रिया तद्धात्वर्थ क्रिया निरूपितं कर्मत्वं विद्यते यतः फलेषु, अतः तस्मात् फलवाचकात् प्रातिपदिकात् अत्र चतुर्थी विभक्ति तदेव अग्रे कथयति स्पष्ट प्रतिपादनाय यद फलानि आहर्तुं याति इत्यर्थः। फलानि आहर्तुं याति इत्यत्र या आहरण क्रिया सा आहरण क्रिया तस्याः आहरण क्रियायाः कृते एव यान क्रिया इति विद्यते। एवमेव पाकाय व्रजति इदमपि उदाहरणं भवितुं शक्नोति न वा। पाकाय व्रजति अर्थात पक्तुम् उद्दिश्य प्रविशति। तो पाकाय व्रजति इत्यत्र चतुर्थी अनेन सूत्रेण भविष्यति न वा इति विचारणीयः। अन्यदुदाहरणं विद्यते नृसिंहाय नमस्कुर्मः। नृसिंहाय नमस्कुर्मः इत्यत्र हि कथं का क्रिया कस्याः क्रियायाः कृते क्रियते इति प्रतिपादयितुं वाक्यं ददाति, वाक्यं प्रयुञ्जते यद नृसिंहम् अनुकूलयितुं। तो अनुकूल रूपा अनुकूलात्मिकाया क्रिया तस्याः तां क्रियाम् उद्दिश्य नमस्कार क्रिया। अतः मुख्या क्रिया ही अत्र स्वपक्षकरणाय स्वाधीनीकरणम् स्वाधीनीकरणमेव अनुकूलं किं भवति, अनुकूलता का भवति, अनुकूलता सा एव भवति यदा अहं वाञ्छामि तद्वदेव तादृशमेव कार्यं यद् कार्यम् अहं वाञ्छामि तादृशमेव कार्यं सा करोति। अथ च कदापि मदीयः विरोधः न क्रियते, विरोधं न करोति, इदमेव अनुकूलता। तो नृसिंहम् अनुकूलयितुं, तो अनुकूलयितुम् इत्यत्र अनुकूलात्मिका या क्रिया तस्याः क्रियायाः कृते नमस्कार क्रिया विधीयते। अतः अत्रापि तुमनन्तो यो धातुः तुमुन प्रत्ययस्य प्रकृतिभूतः या धातुः तद्धातुर्थ क्रिया निरूपितं कर्मत्वं विद्यते। कुत्र नृसिंहपदे इति, अतः तस्मात् नृसिंहपदात् तत्रापि चतुर्थी विभक्तिः नमस्कुर्मः नृसिंहाय नमस्कुर्मः। एवमेव स्वयंभूये नमस्कृत्य इत्यत्र स्वयंभूये नमस्कृत्य इत्यत्रापि स्वयंभुवम् अनुकूलयितुं नमस्करोति। तो नमस्करोति इत्यत्र नमस्कारात्मिकाया क्रिया स्वनिष्ठापकृष्टत्व प्रकारक बोधानुकूलो व्यापारः नमस्कार पदार्थः। तो तद नमस्कारात्मिकाया क्रिया तस्याः क्रियायाः विधानं किमर्थं भवति, तो तस्याः क्रियायाः विधानं अनुकूलाय एव अनुकूलात्मिकाया क्रिया तद क्रियायाः कृते एव नमस्कार क्रिया। अतः अत्रापि स्वयंभुव पदात् स्वयंभुव पदे तुमुन प्रत्ययस्य या प्रकृतिभूतः धातुः तद्धातुर्थ क्रिया निरूपितं कर्मत्वं विद्यते। अतः तत्कर्मवाचकात् प्रातिपदिकात् चतुर्थी विभक्तिः भवति। स्वयंभूये नमस्कृत्य इत्यादि प्रयोगाणां वाक्यानां साधुता भवति।
अद्य अहमत्रैव विरमामि। अद्य अहं पश्यामि यद् अनेके विद्वांसः मध्ये आगत्य अस्माकम् उत्साहं वर्धितवन्तः। प्रोफेसर रामकिशोर त्रिपाठी वर्याः आचार्याः, अन्ये च बहवः आचार्याः सन्ति। यदा केचन विशिष्टाः विद्वांसः पटले आगच्छन्ति तदा उत्साहे वार्धक्यं भवति, उत्साहवर्धनं भवति। गतदिवसे मया दृष्टं यद् प्रोफेसर पंडा महोदयाः यः इदानीं यः सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य पुराणविभागे आचार्याः ते गंगाधर पंडा महोदयाः, मन्ये इदानीं ते कुलपतयः सन्ति एकस्मिन् विश्वविद्यालये। एवं भूताः आचार्याः मध्ये मध्ये आगच्छन्ति अस्मिन् पटले। तान् आचार्यान् दृष्ट्वा मनसि उल्लासः भवति, मनसि उत्साहः भवति। अतः समेषाम् आचार्याणां कृते प्रणामाञ्जलिं विधाय अन्ये च ये मदीयः अनुजाः सन्ति, ये इदानीं मां शृण्वन्ति, तेषां समेषां कृते आशीर्वादं च प्रदाय तेषाम् उत्तरोत्तर उत्कर्षप्राप्तये भगवन्तं विश्वनाथं प्रति स्वकीयां प्रणामाञ्जलिं समर्प्य इदानीम् अहं विरमामि। सर्वेषां कृते धन्यवादाः। नमो नमः।